श्री हनुमत द्वादशनाम स्तोत्रम्। हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति
सर्वत्र विजयी भवेत्। हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामिष्ठः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामिष्ठः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामिष्ठः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामिष्ठः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामिष्ठः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामिष्ठः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामिष्ठः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामिष्ठः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्।
हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानं अञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् इति श्री हनुमान 12 नाम स्तोत्रम् सम्पूर्णम्।